श्री उच्छिष्टगणेशकवचं देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कुले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्वन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वंचकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः।
सर्वसिद्धिप्रदं देवी कवचमृत्युसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचम् उच्छिष्टगणनायकम् सर्ववर्मसु देवेशी इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानावस्त्रविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथप्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननचतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणात् भूपतित्वं च लभते सांगतात् ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदारसुप्रजासौख्यं
सर्वसिद्धिकरं नृणां। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कुले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्वन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः
सर्वसिद्धिप्रदं देवी कवचमृत्युसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचम् उच्छिष्टगणनायकम् सर्ववर्मसु देवेशी इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु पातु मां काममोहितः नग्ननारीरतः पातु पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानावस्त्रविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु पातु मां भगवल्लभः जटाधरः सदा पातु पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मथप्रभुः क्षेत्रपः पिशितं पातु पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननचतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणात् भूपतित्वं च लभते सांगतात् ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम् सुदारसुप्रजासौख्यं
सर्वसिद्धिकरं नृणां। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कुले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्वन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः।
सर्वसिद्धिप्रदं देवी कवचमृत्युसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचम् उच्छिष्टगणनायकम् सर्ववर्मसु देवेशी इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानावस्त्रविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथप्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननचतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणात् भूपतित्वं च लभते सांगतात् ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदारसुप्रजासौख्यं
सर्वसिद्धिकरं नृणां। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कुले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्वन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः
सर्वसिद्धिप्रदं देवी कवचमृत्युसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचम् उच्छिष्टगणनायकम् सर्ववर्मसु देवेशी इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु पातु मां काममोहितः नग्ननारीरतः पातु पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानावस्त्रविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु पातु मां भगवल्लभः जटाधरः सदा पातु पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथप्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननचतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणात् भूपतित्वं च लभते सांगतात् ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदारसुप्रजासौख्यं
सर्वसिद्धिकरं नृणां। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कुले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्वन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वंचकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावूरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः
सर्वसिद्धिप्रदं देवी कवचमृत्युसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचम् उच्छिष्टगणनायकम् सर्ववर्मसु देवेशी इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं परदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानावस्त्रविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथप्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननचतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणात् भूपतित्वं च लभते सांगतात् ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदारसुप्रजासौख्यं
सर्वसिद्धिकरं नृणाम्।